प्रथमं श्रीधरं विद्या द्वितीयं रघुनायकं तृतीयं रामचन्द्रं चतुर्थं रावणान्तकं पञ्चमं लोकपूज्यं च षष्ठमं जानकीपतिं सप्तमं वासुदेवं च श्रीरामं चाष्टमं तथा नवमं जलदस्यामं, दशमं लक्ष्मणाग्रजम् एकादशं च गोविन्दं द्वादशं सेतुबन्धनं द्वादशैतानि नामानि यः श्रद्धयान्वितः अर्धरात्रे तु द्वादश्यां कुष्ठदारिद्र्यनासनम् अरण्ये चैव सङ्ग्रामे अग्नौभयनिवारणं ब्रह्महत्यासुरापानं गोहत्यादिनिवारणं सप्तवारं पटेन्नित्यं सर्वारिष्टनिवारणम् ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः अश्वमेधशतं पुण्यं ब्रह्मलोके गमिष्यति इति श्रीस्कान्दपुराणे उत्तरखण्डे श्री उमामहेश्वरसंवादे श्रीरामद्वादशनामस्तोत्रं सम्पूर्णम्